स्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः। ॐ या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। ॐ या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा। ॐ इन्द्रियाणां शिष्ठात्रिभूतानां चाखिले देवी माहात्म्ये देव्या दूतसंवादो नाम पञ्चमः। श्रीजगदम्बार्पणमस्तु। नमो देव्यै महादेव्यै शिव प्रणतास्मतां गायै सायुधायै सवाहनायै सर्वालङ्कारभूषितायै विष्णुमायादित्रयोविंशतिदेवतासहितायै महासरस्वत्यै महाहुतिं समर्पयामि नमः स्वाहा। महासरस्वत्या इदं नमः। या भया वृक्या अमृकैयवयस्ते अथान सुतरा भव सत्याः सन्तु यजमानस्य कामाः। जय दुर्गे जय दुर्गे जय दुर्गे। ॐ कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् अत्रान्यान् महासुरान् स्वाहा। ॐ केषाञ्चित् पाटयामास नखैः कोष्ठानि। ॐ श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं कृत्स्नं देवी केसरिणा ततः स्वाहा। ॐ चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ। ॐ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ॐ अङ्गायै सायुधायै सर्वायै सर्वालङ्कारभूषितायै शताक्षै धूम्राक्षै महासरस्वत्यै महाहुतिं समर्पयामि नमः स्वाहा। महासरस्वत्या इदं नमः। या भया वृक्या अमृगैयवयस्ते नमोर्म्ये अथा नः सुतरा भव सत्याः सन्तु यजमानस्य कामाः। जय दुर्गे जय दुर्गे जय दुर्गे। ॐ ऋषिरुवाच स्वाहा। ॐ नमः श्रीजगदम्बार्पणमस्तु। नमो देव्यै महादेव्यै नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम्। साङ्गायै सायुधायै सवाहनायै सर्वालङ्कारभूषितायै कर्पूरबीजाधिष्ठात्रे कालिचामुण्डायै देव्यै महासरस्वत्यै महाहुतिं समर्पयामि नमः स्वाहा। महासरस्वत्या इदं नमः। या भया वृक्या अमृगैयवयस्ते नमोर्म्ये अथा नः सुतरा भव सत्याः सन्तु यजमानस्य कामाः। जय दुर्गे जय दुर्गे जय दुर्गे। कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्व्रता स्वाहा। ॐ कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया। ॐ कालकादौर्हृदा मौर्याः कालिकेयाः तथा सुराः युद्धाय सज्जा निर्यान्तु आज्ञयात् परिता मम स्वाहा। ॐ इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्व्रतः स्वाहा। ॐ आयान्तञ्चण्डिका दृष्ट्वा तत्सैन्यपतिभीषणं यास्वनैः पूरयामास धरणी गगनान्तरम्। ॐ ततः सिंहो चण्डिकां यजुः स्वाहा। ॐ यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ। ॐ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलुः आयाता ब्रह्मणशक्तिर्ब्रह्माणीत्यभिधीयते। ॐ तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारीन् कुर्वती व्यचरस्तदा। ॐ कमण्डलुजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणी चाकरोच्छत्रून् येन येन स्मधापतिः स्वाहा। ॐ माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैनवाः पेतुर्विदारिताः पृथ्व्यां रुधिरौघप्रवर्षिणः स्वाहा। चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रेतमसुरेश्वरम्। ॐ वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः तस्य देहात् त्वभौ सुस्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डापीतशो स्वाहा। ॐ मुखे समुद्गता ये स्या रक्तपतान् महासुरान् तां चखादाथ चामुण्डा पपौ तस्य च शोणितम्। ॐ देवी शूलेन वज्रेण बाणैरसिभिर्रश्मिभिः जघान रक्तबीजं तं चण्डीतशोणितम्। ॐ सपपातमही पृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः स्वाहा। ॐ ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्ता शृङ्मदोद्धतः स्वाहा। ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये अष्टमः श्रीजगन्महादेवी नमः प्रकृत्यै भद्रायै नियता प्रणता स्मताम्। सर्वालङ्कारभूषितायै अष्टमातृका सहितायै रक्ताक्षयै देव्यै महासरस्वत्यै महाहुतिं समर्पयामि नमः स्वाहा। महासरस्वत्या इदं नमः यवया वृक्या अमृकै यवयस्ते नमोर्म्ये अथा नः सुतरा भव सत्याः सन्तु यजमानस्य कामाः। जय दुर्गे जय दुर्गे जय दुर्गे। राजोवाच स्वाहा। ॐ विचित्रविदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम्। ॐ भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकारशुम्भो यत्कर्म निशुम्भश्चातिगोपनः स्वाहा। ॐ ऋषिरुवाच स्वाहा। ॐ चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे। ॐ हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्यशुम्भोऽथ मुख्यया सुरसेनया। ॐ तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः तन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः स्वाहा। ॐ आजगाम महावीर्यः शरवर्षमदीवोग्रं मेघयोरिव वर्षतो स्व। ॐ चिच्छेदास्ताञ्चर श्रीदेवी माहात्म्ये नवमः श्रीजगदम्बा नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै रियताः प्रणता स्मता साङ्गायै सायुधायै सर्वहनायै सर्वालङ्कारभूषितायै वाग्भवबीजाधिष्ठात्रे महासरस्वत्यै महाहुतिं समर्पयामि नमः स्वाहा। महासरस्वत्या इदं नमः यवया वृक्या अमृकै यवयस्ते नमोर्म्ये अथा नः सुतरा भव सत्याः सन्तु यजमानस्य कामाः। जय दुर्गे जय दुर्गे जय दुर्गे। ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनौ जग्मुरेकैवासीत् तदाम्बिका। ॐ देव्युवाच स्वाहा। ॐ अहं विभूत्या बहुभिरिह रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव स्वाहा। ॐ ऋषिरुवाच स्वाहा। ॐ ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः। ॐ शरवर्षैः शस्त्रैस्तथा चास्त्रैः सुदारुणैः तयोर्युद्धमभूद्भूय सर्वलोकभयङ्करम्। ॐ दिव्यान्यस्त्राणि शतशो सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः स्वाहा। ॐ छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम्। ॐ ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत तां देवीं दैत्यानामधिपेश्वरः स्वाहा। ॐ तस्यापतत एवाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः शितैर्बाणैश्चर्मचार्ककरामलम्। ॐ अश्वांश्च पातयामास रथं सारथिना सह हताश्वः स तदा दैत्यश्छिन्नधन्वा विसारथिः स्वाहा। ॐ जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः स्वाहा। ॐ सदैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः स्वाहा। ॐ तत्रापि सा निराधारा युधे तेन चण्डिका स्वाहा। ॐ नियुद्धङ्खे तदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकं स्वाहा। ॐ ततो नियुद्धं सुचरं कृत्वा तेनाम्बिकासः उत्पाट्य भ्रामयामास चिक्षेपधरणीतले। ॐ सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया। ॐ तमायां तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पादयामास भित्त्वा शूलेन वक्षसि स्वाहा। ॐ सगतासुः पपातोर्प्यां देवी शूलाग्रविक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वताम्। ॐ सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये दशमः श्रीजगदम्बार्पणमस्तु। नमो देव्यै महादेव्यै प्रकृत्यै भद्रायै नियता प्रणतास्मतां साङ्गायै सायुधायै सवाहनायै सर्वालङ्कारभूषितायै सिंहवाहनायै त्रिशूलपाशधारिण्यै महासरस्वत्यै महाहुतिं समर्पयामि नमः स्वाहा। महासरस्वत्या इदं नमः यावया वृक्या अमृतयवयस्ते नमो अथा नः सुतरा भव सत्याः सन्तु यजमानस्य कामाः। जय दुर्गे जय दुर्गे जय दुर्गे। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य स्वाहा। ॐ आधारभूता जगतस्त्वमेका मही स्वरूपेण तस्थितासि अपां स्वरूपस्थितया त्वयैतदाप्यायते कृत्स्नमलङ्घ्य वीर्ये स्वाहा। ॐ त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भूय मुक्तिहेतु स्वाहा। ॐ विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्स्व त्वयैकया पुरितमुम्बयै तत्काते स्तुतिस्तव्यपरा परोक्तिः स्वाहा। ॐ सर्वभूता यदा देवि भुक्तिमुक्तिप्रदायिने त्वं स्तुता स्तुत एका वा भवन्तु परमोक्तयः स्वाहा। ॐ सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते दुर्गापवर्गदे देवि नारायणि नमोऽस्तु ते स्वाहा। ॐ कलाकाष्ठादिरूपेण परिणामप्रदायिने विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते स्वाहा। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। ॐ सृष्टिस्थितिविनाशानां शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तु ते। ॐ शरणागतदीनार्तपरित्रसीद वैष्णवी रूपे नारायणि नमोऽस्तु ते। ॐ गृहीतोग्रमः चक्रे हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणधयिते नारायणि नमोऽस्तु ते। ॐ किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रि नारायणि नमोऽस्तु ते। ॐ शिवदूती स्वरूपेण हतदैत्यमहा ॐ असुरासृग्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वान्नतापजम्। ॐ रोगानशेषानपहंसा ॐ एतत्कृतं यत्कृतं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेकैर्भूतात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कानगणावरं यं मनसेच्छाच्छ तं वृणुध्वं प्रयच्छामि जगतामुपकारकम्। ॐ देवा ऊचु स्वाहा। ॐ सर्वबाधात्रशनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मत् श्रीदेवी माहात्म्ये नारायणी स्तुतिर्नामैकादशः श्रीजगदम्बार्पणमस्तु। नमो देव्यै महादेव्यै शिवायै। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मता। साङ्गायै सायुधायै सर्वाहनायै सर्वालङ्कारभूजितायै सर्वनारायणी स्वरूपिण्यै महासरस्वत्यै महाहुतिं समर्पयामि नमः स्वाहा। महासरस्वत्या इदं नमः यावया वृक्या अमृकयवयस्ते नमोर्म्ये अथा सुतरा भव। जय दुर्गे जय दुर्गे। श्री जगदम्बार्पणमस्तु। नमो देव्यै महादेव्यै नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मता। साङ्गायै सायुधायै सवाहनायै सर्वालङ्कारभूजितायै बाला त्रिपुरसुन्दरी रूपायै महासरस्वत्यै महाहुतिं समर्पयामि नमः स्वाहा। महासरस्वत्या इदं नमः यावया वृक्या अमृकयवयस्ते नमोर्म्ये अथा नः सुतरा भव। सत्याः सन्तु यजमानस्य कामाः। जय दुर्गे जय दुर्गे जय दुर्गे। വരം പ്രദാനം ചെയ്യുന്ന അധ്യായമാണ് ഇത്. എല്ലാവരും നിന്നിട്ട് പ്രാർത്ഥിച്ചോളൂ, നന്നായിട്ട് പ്രാർത്ഥിച്ചോളൂ, അമ്മേ നാരായണ ജപിച്ചോളൂ. വിഷ്ണുർവിചക്രമേ ത്രേധാനി ദധേ പദം സമൂഢമസ്യ പാം സുരേ. വിഷ്ണവേ നമഃ. ഓം ഋഷിരുവാച സ്വാഹാ. ॐ एतत्ते कथितं भोपदेवी माहात्म्यमुत्तमं स्वाहा। ॐ एवं प्रभावा सा देवी जयेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया। ॐ तया त्वमेष वै।